Shri Ganapati Sharada Gurubhyo Namaha. Welcome to all to singing lyrics of Avadhuta Gita, chapter 6. बहुधा श्रुतयः प्रवदन्ति वयं वियदादिरिदं मृगतो यसमं यदि चैकनिरातरसर्वशिवम् उपमेयमथो ह्युपमा च कथम् अविभक्तिविभक्तिविहीनपरं ननु कार्यविकार्यविहीनपरम् यदि चैकनिरातरसर्वशिवं यजनो च कथं तपनं च कथम् मन एव निरन्तरसर्वगतं ह्यविशालविशालविहीनपरं मन एव निरन्तरसर्वशिवं मनसापि कथं वचसा च कथम् दिनरात्रिविभेदनिराकरणम् उदितानुदितस्य निराकरणं यदि चैकनिरातरसर्वशिवं रविचन्द्रमसोज्ज्वलनश्च कथम् गतकामविकामविभेद इति गतचेष्टविचेष्टविभेद इति यदि चैकनिरातरसर्वशिवं बहिरातरभिन्नमतिश्च कथम् यदि सारविसारविहीन इति यदि शून्यविशून्यविहीन इति यदि चैकनिरातरसर्वशिवं प्रथमं च कथं चरमं च कथम् यदि भेदविभेदनिराकरणं यदि वेदकवेद्यनिराकरणं यदि चैकनिरातरसर्वशिवं तृतीयं च कथं तुरीयं च कथम् गदितं न हि सत्यमिति विदितं न हि सत्यमिति यदि चैकनिरातरसर्वशिवं विषयेन्द्रियबुद्धिमनांसि कथम् गगनं पवनो न हि सत्यमिति धरणीदहनो न हि सत्यमिति यदि चैकनिरातरसर्वशिवं जलदश्च कथं सलिलं च कथम् यदि कल्पितलोकनिराकरणं यदि कल्पितदेवनिराकरणं यदि चैकनिरातरसर्वशिवं गुणदोषविचारमतिश्च कथम् मरणामरणं हि निराकरणं करणाकरणं हि निराकरणं यदि चैकनिरातरसर्वशिवं गमनागमनं हि कथं वदति प्रकृतिः पुरुषो न हि भेद इति न हि कारणकार्यविभेद इति यदि चैकनिरातरसर्वशिवं पुरुषं च कथं वदति तृतीयं न हि दुःखसमागमनं न गुणाद्वितीयस्य समागमनं यदि चैकनिरातरसर्वशिवं स्थविरश्च युवा च शिशुश्च कथम् ननु आश्रमवर्णविहीनपरं ननु कारणकर्तृविहीनपरं यदि चैकनिरातरसर्वशिवम् अविनष्टविनष्टमतिश्च कथम् ग्रसितं च वितथ्यमिति जनितं च वितथ्यमिति यदि चैकनिरातरसर्वशिवम् अविनाशि विनाशि कथं हि भवेत्
पुरुष पुरुषस्य विनष्टमिति वनिता वनितस्य विनष्टमिति यदि चैकनिरन्तर सर्वशिवम् अविनोद विनोदमतिश्च कथम् यदि मोहविषादविहीनपरो यदि संशयशोकविहीनपरः यदि चैकनिरन्तर सर्वशिवम् अहमिति ममेति कथञ्च पुनः ननु धर्मविधर्मविनाश इति ननु बन्धविबन्धविनाश इति यदि चैकनिरन्तर सर्वशिवम् इह दुःखविदुःखमतिश्च कथम् न हि याज्ञिकयज्ञविभाग इति न हुताशनवस्तुविभाग इति यदि चैकनिरन्तर सर्वशिवम् वद कर्मफलानि वदन्ति कथम् ननु शोकविशोकविमुक्त इति ननु दर्पविदर्पविमुक्त इति यदि चैकनिरन्तर सर्वशिवम् ननु रागविरागमतिश्च कथम् न हि मोहविमोहविकार इति न हि लोभविलोभविकार इति यदि चैकनिरन्तर सर्वशिवम् ह्यविवेकविवेकमतिश्च कथम् त्वमहं न हि हन्त कदाचिदपि कुलजातिविचारमसत्यमिति अहमेव शिवः परमार्थ इति अभिवादनमत्र करोमि कथम् गुरुशिष्यविचारविशीर्ण इति उपदेशविचारविशीर्ण इति अहमेव शिवः परमार्थ इति अभिवादनमत्र करोमि कथम् न हि कल्पितदेहविभाग इति न हि कल्पितलोकविभाग इति अहमेव शिवः परमार्थ इति अभिवादनमत्र करोमि कथम् सरजो विरजो न कदाचिदपि ननु निर्मलनिश्चलशुद्ध इति अहमेव शिवः परमार्थ इति अभिवादनमत्र करोमि कथम् न हि देहविदेहविकल्प इति अनृतं चरितं न हि सत्यमिति अहमेव शिवः परमार्थ इति अभिवादनमत्र करोमि कथम् विन्दति विन्दति न हि अत्र छन्दो लक्षणं न हि तत्र समरसमग्नो भावितपूतः प्रलपति तत्त्वं परमवधूतः ನಮಸ್ತೆ ಶಾರದೆ ದೇವಿ ಕಾಶ್ಮೀರ ಪುರವಾಸಿನಿ ತ್ವಾಮಹಂ ಪ್ರಾರ್ಥೆಯೇ ನಿತ್ಯಂ ವಿದ್ಯಾದಾನಂಚ ದೇಹಿಮೆ ನಮಸ್ಕಾರ.